अभवत्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। मित्राणि, सर्वेभ्यः नमः। पूर्वमेघः समापितः अस्ति। आदौ उक्तमासीत् पूर्वमेघे रामगिरितः अलकानगरपर्यन्तं गमनमार्गः वर्णितः अस्ति। तत्सम्बद्धाः अन्ये केचन विषयाः तत्र निरूपिताः सन्ति इति उक्तमस्ति। तेन मार्गेण गतः मेघः इदानीम् अलकानगरं प्राप्तवान् अस्ति इति चिन्तयामः। उत्तरमेघे आदौ अलकानगरस्य वर्णनं क्रियते, अनन्तरं तत्र विशिष्य यक्षस्य गृहस्य वर्णनं क्रियते, पुनः तस्य प्रियतमायाः यक्ष्याः वर्णनादिकम् अस्ति, अन्ते ताम् उद्दिश्य सन्देशस्य श्रावणम् अस्ति। एते विषयाः उत्तरमेघे सन्ति। तत्रापि कांश्चित् श्लोकान् चित्वा तेषां पाठनाय प्रयासः क्रियते। उत्तरमेघे प्रथमः श्लोकः एषः अस्ति। विद्युत्वन्तं ललितवनिताः सेन्द्रचापं सचित्राः संगीताय प्रहतमूरजाः स्निग्धगम्भीरघोषम् अन्तस्तोऽयं मणिमयभुवः तुङ्गमभ्रं लिहाग्राः प्रासादास्त्वां तुलयितुमलं यत्र तैस्तैर्विशेषैः इति श्लोकः अस्ति। विद्युत्वन्तं ललितवनिताः सेन्द्रचापं सचित्राः संगीताय प्रहतमुरजाः स्निग्धगम्भीरघोषम् अन्तस्तोऽयं मणिमयभुवः तुङ्गम् अभ्रं लिहाग्राः प्रासादाः त्वां तुलयितुम् अलं यत्र तैः तैः विशेषैः। अस्य श्लोकस्य कथनावसरे यक्षः स्वकीयां प्रियनगरीं अलकां सम्यक् स्मरति। सः पूर्वतनेषु श्लोकेषु मेघस्य बहु वर्णनं कृतवान् अस्ति। भवान् तादृशः एतादृशः, भवतः शरीरम् एतादृशं बहु वर्णितवान् अस्ति। इदानीं सः यदा अलकानगर्याः विषयं वदति, स्मरति, तदा सः चिन्तयति, मेघमुद्दिश्य वदति च, भवान् एतादृशः विशिष्टः अस्ति इति तु सत्यं, किन्तु मदीयायाः अलकानगर्याः प्रासादाः ये सन्ति, प्रासादाः उन्नतानि भवनानि ये सन्ति, ते प्रासादाः तैः तैः विशेषैः भवन्तं तुलयितुम् अलम्। भवता सह तुलनां प्राप्नुवन्ति ते सर्वे भवनविशेषाः। तुत एतादृश गुणविशेषण विशिष्टः भवान् एकः अस्ति। भवान् मम नगरम् अलकापुरीं गत्वा पश्यति चेत् तत्र भवन्तं समीकर्तुं योग्याः, तुलयितुं समीकर्तुं समर्थाः बहवः प्रासादाः सन्ति। कथं सर्वदृष्ट्या त्वां तुलयितुं योग्याः कथम् इति चेत् सः वदति एकैकं विशेषं।
भवान् अस्ति विद्युत्वान् अस्ति, विद्युत्वान् भवान् अस्ति, विद्युत् तडित् भवति अस्ति, अतः भवान् अस्ति तडित्वान् अथवा विद्युत्वान् भवान् अस्ति। किन्तु तत्रत्य प्रासादेषु काः सन्ति इति चेत् ललितवनिताः, चञ्चलाः सुन्दर्यः वनिताः तेषु भवनेषु भवन्ति। भवति विद्युत् अस्ति, तेषु भवनेषु ललितवनिताः सन्ति। एतद् अवगन्तव्यं। ललितवनिताः प्रासादाः, अन्ते प्रासादाः इति विशेष्यं, तस्य प्रासादस्य विशेषणानि कानिचित् सन्ति। के इति चेत् ललितवनिताः प्रासादाः, ललिताः वनिताः येषु सन्ति ते प्रासादाः ललितप्रासादाः, ललितवनिताः प्रासादाः। इत्युक्ते विद्युत्वन्तं भवन्तं ललितवनिताः प्रासादाः तुलयितुम् अलम्। पुनः सेन्द्रचापं भवन्तं, भवति नाम मेघस्य शरीरे इन्द्रचापः भवति, इन्द्रधनुः, सप्तवर्णोपेतम् इन्द्रधनुः तत्र दृश्यते। अतः भवान् अस्ति इन्द्रचापसहितः, सेन्द्रचापः अस्ति। ते च प्रासादाः कथं सन्ति इति चेत् सचित्राः, चित्रसहिताः। तेषु प्रासादेषु तत्र तत्र भित्तिषु सुन्दराणि चित्राणि रचितानि भवन्ति। अतः ते च प्रासादाः सन्ति सचित्राः। पुनः भवान् स्निग्धगम्भीरघोषः अस्ति। मेघः कदाचित् गर्जति चेत् स्निग्धः गम्भीरः घोषः, शब्दः बहिरागच्छति। भवति स्निग्धगम्भीरघोषः अस्ति। तेषु भवनेषु किमस्ति इति चेत् संगीताय मुरजानां प्रहननं तत्र क्रियते। मुरजाः वाद्यविशेषाः, मृदङ्गाः, तेषां हननं ताडनं क्रियते। अतः प्रहतमुरजाः ते प्रासादाः। किन्निमित्तं तद् प्रहननं भवति इति चेत् संगीताय। अतः संगीताय प्रहतमुरजाः ते प्रासादाः। त्वं तु असि स्निग्धगम्भीरघोषः, अतः स्निग्धगम्भीरघोषं त्वां संगीताय प्रहतमुरजाः ते प्रासादाः तुलयितुम् अलम्। ततः अग्रे अन्तस्तोऽयं मणिमयभुवः। भवान् कीदृशः अस्ति इति चेत् अन्तस्तोयः, अन्तः तोयं यस्य सः अन्तस्तोयः, इत्युक्ते भवतः शरीरस्य अन्तः जलम् अस्ति। अन्तस्तोयः त्वम् असि। तत्र तु मणिमयभुवः, तत्रत्य भूमिः कुट्टिमादिकं कीदृशमस्ति इति चेत् मणिमयमस्ति, मणिभिः उपेतमस्ति। अतः तत्रत्याः भुवः बहुवचनं, मणिमयभुवः सन्ति, ते पुनः प्रासादाः। अतः मणिमयभुवः ते प्रासादाः। पुनः भवान् कीदृशः अस्ति इति चेत् तुङ्गः अस्ति, उन्नतः अस्ति। ते च प्रासादाः कीदृशाः सन्ति इति चेत् अभ्रंलिहाग्राः। तेषां भवनानाम् अग्रभागाः अभ्रं लिहन्ति। आकाशः अस्ति, आकाशस्य स्पर्शं कुर्वन्ति इति तात्पर्यम्। गगनचुम्बीनि भवनानि, गगनचुम्बिनः सन्ति ते प्रासादाः। अभ्रंलिहाग्राः सन्ति ते च प्रासादाः। एवं ते च प्रासादाः
तैः तैः विशेषैः, विशेषाः के एते विशेषाः ललितवनिताः सचित्राः संगीताय प्रहतमुरजाः इत्यादयः सर्वेपि विशेषाः। तैः तैः विशेषैः भवन्तं तुलयितुम् अलम्। आम भवन्तं समीकर्तुं भवता सह वयं समानाः स्मः इति ख्यापयितुं ते अलं समर्थाः सन्ति। अतः भवान् अहमेव अतिविशिष्टः इति मा चिन्तयतु इति व्यङ्ग्यमुखेन वदन् अस्ति सः। अतः सर्वदृष्ट्यापि भवन्तं तुलयितुं समर्थाः अलकानगर्याः प्रासादाः सन्ति इति कथयति। तर्हि अन्वयः एवं वक्तव्यः, विद्युत्वन्तं प्रथमं मेघ संबंधिनं विशेष्यं एकत्र आनयामः। विद्युत्वन्तं सेन्द्रचापं स्निग्ध गंभीर घोषम अंतस्तोयं तुंगम त्वां ललितवनिताः सचित्राः संगीताय प्रहतमुरजाः मणिमय भुवः अभ्रंलिहाग्राः प्रासादाः तैः तैः विशेषैः तुलयितुम् अलम्। भवन्तं समीकर्तुं तेपि समर्थाः सन्ति इति अस्य श्लोकस्य अर्थः। सर्वदापि वयं यदा कदाचित् स्वनगरविषये वदामः, यादृशमपि भवतु तद् अस्माकं नगरम् एतादृशं सुन्दरम् इति वदामः। अहमपि कथनसमये वदामि मङ्गलूरुनगरं तावत् सुन्दरम् इति वदामि। एवमेव सोऽपि अलकानगर्याः विषये वदन् अस्ति, स्वस्य नगरस्य विषये अत्यन्तं प्रेम्णा वदन् अस्ति। पुनः अपि कैश्चित् श्लोकैः स्वनगरस्य रामणीयकं वर्णयति सः। यत्रोन्मत्तभ्रमरमुखराः पादपानित्यपुष्पाः हंसश्रेणीरचितरशना नित्यपद्मानलिन्यः केकोत्कण्ठा भवनशिखिनो नित्यभास्वत्कलापाः नित्यज्योत्स्नाः प्रतिहततमो वृत्तिरम्याः प्रदोषाः। यत्र उन्मत्तभ्रमरमुखराः पादपाः नित्यपुष्पाः हंसश्रेणीरचितरशनाः नित्यपद्माः नलिन्यः केकोत्कण्ठाः भवनशिखिनः नित्यभास्वत्कलापाः नित्यज्योत्स्नाः प्रतिहततमो वृत्तिरम्याः प्रदोषाः। तस्य अलकानगरस्य विशेषाः के के इति चेत्, तत्र ये पादपाः सन्ति ते पादपाः नित्यपुष्पाः। तत्र ये वृक्षाः भवन्ति तेषु वृक्षेषु सर्वदापि पुष्पाणि भवन्ति। लोके ये वृक्षाः भवन्ति तेषु ऋतुपरिवर्तनेन कदाचित् पुष्पाणि दृश्यन्ते, कदाचित् पुष्पाणि न दृश्यन्ते। वसन्तकाले सर्वत्रापि पुष्पाणि दृश्यन्ते, किन्तु मम नगरे तु पादपाः नित्यपुष्पाः, सर्वदा पुष्पसहिताः एव वृक्षाः। यतः तथा पुष्पाणि सन्ति अतः ते वृक्षाः उन्मत्तभ्रमरमुखराः। तानि पुष्पाणि उद्दिश्य भ्रमराः आगच्छन्ति।
कीदृशाः भ्रमराः इति चेत् पुष्पमाधुर्येण ते उन्मादं प्राप्तवन्तः। अतः उन्मत्तभ्रमराः तत्र आगत्य शब्दं कुर्वन्तः भवन्ति, गुञ्जनं कुर्वन्तः भवन्ति। अतः उन्मत्तभ्रमरैः ते च वृक्षाः मुखराः शब्दायमानाः भवन्ति, शब्दं कुर्वन्तः भवन्ति। अतः यत्र नाम यस्मिन् अलकानगरे पादपाः नित्यपुष्पाः उन्मत्तभ्रमरमुखराः सन्ति। अनन्तरं तत्र तत्र नलिन्यः सन्ति, सरांसि सन्ति, नलिन्यः सन्ति। ताश्च नलिन्यः कथं सन्ति इति चेत् नित्यपद्माः नलिन्यः। तत्र सर्वदापि पद्मानि विकसितानि भवन्ति, सर्वदा कमलानि विकसितानि भवन्ति। अतः ताः नलिन्यः नित्यपद्माः भवन्ति। नित्यं पद्मानि यासु ताः नित्यपद्माः नलिन्यः। पुनः तत्र हंसश्रेणी रचितरशनाः नलिनी। नलिनी कथमस्ति इति चेत् काचित् स्त्री इव अस्ति। तस्याः स्त्रियः रशना भवति। रशना नाम आभरण विशेषः, मेखला रशना भवति। एतासां नलिनीनां रशना का इति चेत् हंसश्रेणी रचितरशनाः। हंसानां श्रेण्यः, हंसानां पंक्तयः, नाम हंस पंक्तयः तत्र आगत्य रशनारूपेण स्थिताः भवन्ति। अतः एतासु नलिनीषु हंसानां श्रेणयः रशनारूपेण दृश्यन्ते। अतः हंसश्रेणी रचितरशनाः नित्यपद्माः भवन्ति नलिन्यः। पुनः वदति मदीये तस्मिन् अलकानगरे भवनेषु शिखिनः भवन्ति। शिखिनः मयूराः। शिखा अस्य अस्ति इति शिखी, मयूरस्य शिरसि शिखारूपेण किञ्चित् भवति खलु, अतः सः मयूरः शिखी इति कथ्यते। ते च शिखिनः, अरण्यशिखिनः न, गृहेषु पालिताः मयूराः, अतः भवनशिखिनः। ते च भवनशिखिनः केकोत्कण्ठाः, केकारवं कुर्वन्ति उत्कण्ठया। केकोत्कण्ठाः भवनशिखिनः सन्ति। ते च भवनानां मयूराः नित्यभास्वत्कलापाः। तेषां कलापः नाम बर्हबारः यः अस्ति सः सर्वदापि भास्वन् भवति, नाम विकसितं शोभायमानमेव भवति। इदानीम् अस्माकं लोके अन्यत्र कुत्रापि वा वर्तमानाः मयूराः सन्ति चेत् कदाचित् वर्षाकाले मेघस्य दर्शनं भवति चेत्, मेघगर्जनं श्रूयते चेत् ते भास्वत्कलापाः भवन्ति, विकसितबर्हाः भवन्ति। किन्तु मदीये अलकानगरे तु नित्यभास्वत्कलापाः सन्ति, भवनशिखिनः। अन्ते च वदति तत्र प्रदोषाः कथं सन्ति, रात्र्यः कथं सन्ति इति चेत् नित्यज्योत्स्नाः। सर्वदापि तत्र चन्द्रिका भवति। शुक्लपक्षे केवलम् इति न, पूर्णिमायाः समीपे अन्यत्र भवति चेत् अत्र सर्वदापि ज्योत्स्ना भवति। नित्यज्योत्स्नाः प्रदोषाः। यतः सर्वदापि ज्योत्स्ना भवति तस्मात् कारणात् प्रतिहत तमो वृत्ति रम्या। तमो वृत्तिः, अंधकार वृत्तिः या अस्ति सा च अंधकार वृत्तिः प्रतिहता भवति। ज्योत्स्नया अंधकार वृत्तिः प्रतिहता भवति।
तस्मात् कारणात् प्रदोषा इतोपि रम्या भवति। तस्मात् कारणात् नित्यज्योत्स्नाः प्रतिहततमो वृत्तिरम्याः प्रदोषाः। अतः पुनः एकवारं चिन्तयामः। यत्र नाम यस्मिन् अलकानगरे पादपाः नित्यपुष्पाः उन्मत्तभ्रमरमुखराश्च सन्ति भवन्ति। नलिन्यः हंसश्रेणीरचितरशनाः नित्यपद्माश्च तिष्ठन्ति। भवनशिखिनः केकोत्कण्ठाः नित्यभास्वत्कलापाश्च भवन्ति। तथैव प्रदोषाः रात्रयः नित्यज्योत्स्नाः प्रतिहततमो वृत्त्या इतोपि रम्याः अतीव आकर्षिकाः। अतः प्रतिहततमो वृत्तिरम्याः भवन्ति प्रदोषाः। इत्युक्ते एकया दृष्ट्या अत्र सर्वत्रापि व्यतिरेकः उच्यते, विशेषः अस्ति। व्यतिरेको विशेषश्चेदित्युच्यते किल। यद्वर्णयति तत्र अन्यस्मादपि बहवः विशेषाधिकाः सन्ति। एवम् अस्य वर्णनं कृतमस्ति। ततः अग्रिमश्लोकः पुनः अलकानगरस्यैव वैशिष्ट्यं वर्णयति। आनन्दोत्थं नयनसलिलं यत्र नान्यैर्निमित्तैः नान्यस्तापः कुसुमशरजादिष्टसंयोगसाध्या नाप्यन्यस्मात् प्रणयकलहात् विप्रयोगोपपत्तिः वित्तेशानां न च खलु वयो यौवनादन्यदस्ति। आनन्दोत्थं नयनसलिलं यत्र न अन्यैः निमित्तैः न अन्यः तापः कुसुमशरजात् इष्टसंयोगसाध्यात् न अपि अन्यस्मात् प्रणयकलहात् विप्रयोगोपपत्तिः वित्तेशानां न च खलु वयः यौवनात् अन्यत् अस्ति। मदीये तस्मिन् अलकापत्तने ये निवसन्ति ते सर्वेपि वित्तेशाः। सामान्यतः वित्तेश शब्देन कुबेरः उच्यते। अत्र सर्वेपि वित्तेशाः, यक्षाः सर्वेपि धनिकाः अत्र वित्तेश शब्देन यक्षाः उच्यन्ते। एते सर्वेपि वित्तेशाः ये सन्ति ते नयनसलिलं नयनजलं नेत्रजलं नाम किम् अश्रु इत्यर्थः। अश्रु वयं कदा पातयामः श्रावयामः इति चेत् यदा कदाचित् यत्किञ्चित् दुःखं भवति चेत् दिने विविधाः दुःखप्रसङ्गाः भवन्ति। यदा दुःखम् आपतति तदा वयम् अश्रूणि मुञ्चामः। अत्र यक्षाः ये सन्ति तेषामपि नयनात् सलिलं बहिरागच्छति। नयनसलिलम् अस्ति, किन्तु कीदृशं तद् नयनसलिलम् इति चेत् आनन्दोत्थम्, आनन्दकारणतः उत्थितम् आनन्दोत्थं नयनसलिलम्। अश्रु श्रावयन्ति इति तु सत्यं, किन्तु तत् दुःखाश्रु नास्ति, किन्तु आनन्दाश्रु। आनन्दोत्थमेव नयनसलिलं भवति, न अन्यैः निमित्तैः। अन्यैः कैः अपि कारणैः इत्युक्ते केऽपि आगत्य ताडितवन्तः, अन्या काचित् पीडा अभवत्, असह्या वेदना अभवत्, तस्मात् कारणात् नेत्राश्रु बहिरागच्छति इति नास्त्येव। अतः नयनसलिलं भवति चेत् आनन्दोत्थमेव भवति, आनन्दकारणात् उद्गतं, न तु अन्यैः निमित्तैः। तथैव तेषां कोऽपि तापः एव नास्ति वा?
अस्माकं तु महान् घर्मः अस्ति चेत् अत्यधिकः तापः भवति, पुनः अतीव दुःखं भवति चेदपि तापः भवति, ज्वरः अधिकः भवति चेत् तापः भवति। तेषां तापः नास्ति वा इति पृच्छ्यते चेत् नान्यस्तापः, अन्यः तापः नास्ति। कश्चन तापः अस्ति, सः कः इति चेत् कुसुमशरजात् इष्टसंयोग साध्यात्। इष्टस्य जनस्य संयोगः यदा भवति, प्रियस्य जनस्य संयोगः यदा भवति, इष्टजनस्य संयोगः, तदा कुसुमशरजात् मन्मथस्य बाणात् इष्टसंयोगः यदा भवति, तदा इष्टसंयोगसमये उद्वेगवशात् सन्तोषाधिक्यवशात् शरीरे तापः भवति। एतस्मात् तापात् विना अन्यः तापः नास्ति। कुसुमशरजात् इष्टसंयोगसाध्यात् अन्यः तापः नास्ति तत्र। तथैव विप्रयोगोपपत्तिः, विप्रयोगः नाम विरहः। तत्र विरहस्य उपपत्तिः, विरहस्य प्राप्तिरेव नास्ति वा? कदापि विरहः न भवति वा इति पृच्छ्यते चेत् प्रणयकलहात् अन्यस्मात् विरहः भवति कदाचित्। कदा इति चेत् कदाचित् प्रेयसी प्रियकरयोर्मध्ये कलहः भवति। सः कीदृशः कलहः? प्रणयकलहः। प्रणयकलहः नाम तदा यः विरहः भवति तस्य अवधिः अत्यन्तम् अल्पः भवति, अर्धघण्टानन्तरं पुनः मेलनं भवति। अतः प्रणयकलहात् अन्यः, अन्यस्मात् विप्रयोगोपपत्तिः, विरहस्य उपस्थितिः न भवति एव। अनन्तरं तेषां वित्तेषाणां वयः यौवनात् अन्यत् नास्ति। ते सर्वदापि यौवनस्थितावेव भवन्ति। तेषां पुनः बाल्यम् इति वा अथवा वार्धकम् इति वा नास्ति एव। सर्वेपि यक्षाः सर्वदा युवानः एव तिष्ठन्ति। अतः यौवनात् अन्यत् वयः वित्तेषाणां नास्ति। अतः यत्र आनन्दोत्थं नयनसलिलम् अस्ति न तु अन्यैः निमित्तैः। तथैव यत्र अन्त तापः कुसुमशरजात् इष्टसंयोगसाध्यात् अन्यः तापः नास्ति। प्रणयकलहात् विप्रयोगोपपत्तिः अस्ति, न तस्मात् अन्यः। तथैव वित्तेषाणां यौवनात् अन्यत् वयः नास्ति। एवं प्रकारेण बहुवैशिष्ट्यं वर्णितम् अस्ति। अन्तिमः श्लोकः अद्यतनः। मन्दाकिन्या सलिलशिशिरैः सेव्यमाना मरुद्भिः मन्दाराणाम् अनुतटरुहां छायया वारितोष्णाः अन्वेष्टव्यैः कनकसिकता मुष्टिनिक्षेपगूढैः संक्रीडन्ते मणिभिरमर प्रार्थिता यत्र कन्याः। मन्दाकिन्याः सलिलशिशिरैः सेव्यमानाः मरुद्भिः मन्दाराणाम् अनुतटरुहां छायया वारितोष्णाः अन्वेष्टव्यैः कनकसिकता मुष्टिनिक्षेपगूढैः संक्रीडन्ते मणिभिः अमरप्रार्थिताः यत्र कन्याः। यत्र नाम यस्मिन् अलकानगरे कन्याः, युवत्यः, बालिकाः, कन्याः संक्रीडन्ते, क्रीडां कुर्वत्यः भवन्ति। आनन्देन यक्ष्यः, यक्षकन्याः आनन्देन क्रीडन्त्यः भवन्ति। कुत्र इति चेत् मन्दाकिन्याः सलिलशिशिरैः मरुद्भिः सेव्यमानाः सत्यः। मन्दाकिन्याः मरुद्भिः
सलिलशिशिरैः सेव्यमानाः। मंदाकिनी नदी अस्ति आकाशगंगा, तस्याः सकाशात् मरुत् वायुः वायवः आगच्छन्ति। वायुः तत्र जलमपि आनयति, ते च वायवः जलेन शिशिराः भवन्ति, शीतलाः भवन्ति। तादृशाः शीतलाः वायवः आगत्य एतासां सेवनं कुर्वन्ति। तादृशैः वायुभिः सेव्यमानाः एताः। मंदाकिन्याः सलिलशिशिरैः मरुद्भिः सेव्यमानाः। मंदाराणाम् अनुतटरुहां छायया वारितोष्णाः। तत्र इदानीं देवगंगा अस्ति, तस्याः अनुतटं तटम् अनुसृत्य रोहन्ति तादृशाः वृक्षाः सन्ति। के वृक्षाः इति चेत् मन्दारवृक्षाः। तटे ये रूढाः सन्ति मन्दारवृक्षाः, ते च मन्दारवृक्षाः किं कुर्वन्ति इति चेत् छायां कल्पयन्ति एतासां क्रीडार्थं। छायया आतपं वारयन्ति, उष्णं वारयन्ति। अतः अनुतटरुहां मन्दाराणां छायया वारितोष्णाः सत्यः एताः। ताः क्रीडां कुर्वत्यः भवन्ति। कां क्रीडाम् इति चेत् विशिष्टा काचित् क्रीडा वर्णिता अस्ति। बालाः कदाचित् किमपि वस्तु स्वीकृत्य नयन्ति, पुलिनराशिः अस्ति चेत्, सिकता राशिः अस्ति चेत् राशि मध्ये तद् वस्तु गोपयन्ति। अन्यैः आगत्य तद् कुत्र अस्ति इति अन्वेषणं करणीयम्। तादृशी काचित् देशीया क्रीडा अस्ति। तादृशीं क्रीडां कुर्वत्यः भवन्ति। तत् किं करणीयम् इति चेत् कनकसिकता मुष्टिनिक्षेपगूढैः अन्वेष्टव्यैः मणिभिः मणीन् स्वीकृत्य तत्र कुत्रचित् स्थापयति। तत् कुत्र इति चेत् यत्र कनकसिकताः सन्ति, सुवर्णवर्णाः सिकताः सन्ति, कनकसिकताः सन्ति, तादृश कनकसिकतानां मुष्टयः मुष्टीनां निक्षेपं कुर्वन्ति। निक्षेपेन ते गूढाः सन्ति। सुवर्णवर्णस्य सिकतानां स्थापनेन एते मणयः यथा न दृश्येरन् तथा कल्पितवत्यः भवन्ति। अतः कनकसिकता मुष्टिनिक्षेपगूढैः मणिभिः अन्वेष्टव्यैः। ते च मणयः अन्वेष्टव्याः। मणीनाम् अन्वेषणं करणीयं, तदा एव क्रीडा। तादृशक्रीडाभिः अन्वेष्टव्यैः तादृशैः मणिभिः अमरप्रार्थिताः सत्यः। अमराः क्रीडितुं तत्र आगच्छन्ति देवाः, ते प्रार्थनां कुर्वन्ति। अतः अमरप्रार्थिताः, अमरैः प्रार्थिताः एताः कन्याः तादृशैः मणिभिः संक्रीडन्ते, क्रीडाम् आचरन्ति। तर्हि मंदाकिन्याः सलिलशिखरैः मरुद्भिः सेव्यमानाः सत्यः। अनुतटरुहां मंदाराणां छायया वारितोष्णाः कन्याः कनकसिकता मुष्टिनिक्षेपगूढैः अन्वेष्टव्यैः मणिभिः अमरप्रार्थिताः, अमरैः प्रार्थिताः भूत्वा एताः कन्याः तत्र संक्रीडन्ते। नाम मदीयम् अलकानगरं तादृशं सुन्दरमस्ति यत्र सर्वदापि सुखेन यक्षकन्यकाः क्रीडन्त्यः भवन्ति इति अत्र वर्णनं कृतमस्ति। आहत्य अलकानगरस्यैव विशेषवर्णनम् अत्र कृतमस्ति। समयः जातः।